नारायणा अखिलगुरो भगवन्नमस्ते नारायणीयम् दशकम् इरुपतिमून् प्राचेतशस्तु भगवन्नपरोहिदक्षः तुल्सेवनम् व्यदिदसर्गविवृत्तिकामः आविर्बभूविद तदा लसदष्टबागुः तस्मै वरम् ददिदताम् च वदूमसिक्नीम् तस्यात्मजास्तुयुदमीश पुनः सहस्रम् श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र भक्तोत्तमस्त्व ऋषिरनुग्रहमेव मेने षष्ट्या तदो दुहितृभिः सृजदः कुलौघान् दौहित्रसूनुरदतस्य स विश्वरूपक खलु सर्वजैत्रः प्राक्सूरसेन विषये किल चित्रकेदुः पुत्राग्रही नृपतिरङ्गिरसप्रभावाद् लब्ध्वैकपुत्रमदतत्र हते सपत्नी सङ्गैरमुह्यदवशस्तव माययासौ तम् नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावदुपदर्श्यसुदस्य जीवम् कस्यास्मि पुत्र इति तस्य गिराविमोहम् त्यक्त्वा त्वदर्चनविदौ नृपदिम् न्ययुक्त स्तोत्रम् च मन्द्रमपि नारदतोदलब्ध्वा तोषाय सेशवबुषौ ननु ते तपस्यन् विद्यादराधिपतिताम् स हि लब्ध्वाप्य कुण्डमदिरन्न बचद्भवन्तम् तस्मै मृणालदवलेन सहस्रशीष्णा रूपेण बन्दनुदि सिद्धगणावृतेन प्रादुर्भवन्न चिरतो नुदुभिः प्रसन्नः दद्वात्मतत्त्वमनुगृह्य तिरो ददाद त्वद्भक्तमौ निरदसोऽपि च लक्षलक्षम् वर्षाणिह शुलमनाभुवनेषु कामम् सङ्गापयन् गुणगणम् तव सुन्दरीभिः सङ्कातिरेकरहितो ललितम् चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्न नूनम् सरोप्य गिरिमाप्यमहल्समाजे निःसङ्गमङ्गकृतवल्लभ मङ्गजारिम् तम् शङ्करन् परिहसन् मुमयाभिषेबे निःसम्भ्रम स्वयमयाचिदशापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोगी भक्त्यात्मतत्त्वकदनैः समरे विचित्रम् शत्रोरपि भ्रममपास्य कथ पदम् ते तुल्सेवनेन दिदिरिन्द्र वदोद्यतापी ता तत्युतेन्द्र सुहृदो मरुतोऽभिलेपे दुष्टाशयेऽभिशुभदैव भवन्निषेवा तत्तादृशस्त्वमवमाम् पवनालयेश नारायणा अखिलगुरो गुरो भगवन्नमस्ते हरे कृष्णा रप्पा नारायणा नारायणा नारायणा